आज मैं अन्नपूर्णा अष्टोत्तर शतनामावली पढ़ने जा रही हूँ। ओम अन्नपूर्णाय नमः, ओम शिवाय नमः, ओम देव्यै नमः, ओम भीमाय नमः, ओम पुष्टयै नमः, ओम सरस्वत्यै नमः, ओम सर्वज्ञाय नमः, ओम पार्वत्यै नमः, ओम दुर्गाय नमः, ओम सर्वाण्यै नमः, ओम शिववल्लभाय नमः, ओम वेदवेद्याय नमः, ओम महाविद्याय नमः, ओम विद्यादात्रै नमः, ओम विशारदाय नमः, ओम कुमार्यै नमः, ओम त्रिपुराय नमः, ओम बालाय नमः, ओम लक्ष्मण्यै नमः, ओम भवहारिण्यै नमः, ओम भवान्यै नमः, ओम विष्णुजनन्यै नमः, ओम ब्रह्मादिजन्यै नमः, ओम गणेशजनन्यै नमः, ओम शक्त्यै नमः, ओम कुमारजनन्यै नमः, ओम शुभाय नमः, ओम भोगप्रदाय नमः, ओम भगवत्यै नमः, ओम भक्तभीष्टप्रदान्यै नमः, ओम भवरोगहराय नमः, ओम भव्याय नमः, ओम शुभ्राय नमः, ओम परम मंगलाय नमः, ओम भवान्यै नमः, ओम चंचलाय नमः, ओम गौर्यै नमः, ओम चारुचंद्रकलाधाराय नमः, ओम विशालाक्षाय नमः, ओम विश्वमाताय नमः, ओम विश्वद्वन्द्याय नमः, ओम विलासिन्यै नमः, ओम आर्याय नमः, ओम कल्याणनिलयाय नमः, ओम रुद्राण्यै नमः, ओम कमलासनाय नमः, ओम शुभप्रदाय नमः, ओम शुभाय नमः, ओम अनंताय नमः, ओम मतपीनपयोधराय नमः, ओम अम्बाय नमः, ओम संहारमथनये नमः, ओम मृडान्यै नमः, ओम सर्वमंगलाय नमः, ओम विष्णु संवेदिताय नमः, विष्णु संसेविताय नमः, ओम सिद्धाय नमः, ओम ब्रह्मण्ये नमः, ओम सुरसेविताय नमः, ओम परमानंददाय नमः, ओम शांतयै नमः, ओम परमानंदरूपिण्यै नमः, ओम परमानंदप्रयाय नमः, ओम परोपकारनिरताय नमः, ओम परमायाय नमः, ओम भक्तवत्सलाय नमः, ओम पूर्णचंद्र भवदनाय नमः, ओम पूर्णचंद्रनिभाशुकाय नमः, ओम शुभलक्षण संपन्नाय नमः, शुभानंदगुणार्वणाय नमः, शुभाय नमः, सौभाग्यनिलयाय नमः, शुभप्रदाय नमः, रीतिप्रियाय नमः, ओम चंडिकाय नमः, ओम चंडमदन्यै नमः, ओम चंडदर्पनिवारिण्यै नमः, ओम मार्तंड नयनाय नमः, ओम साधवे नमः, ओम पुंडरीकहराय नमः, ओम पूर्णाय नमः, ओम पुण्यप्रदाय नमः, ओम पुण्यरूपिणे नमः, ओम मातातीताय नमः, ओम श्रेष्ठमायाय नमः, ओम श्रेष्ठधर्माद्भवन्दिताय नमः, ओम आश्रिष्टये नमः, ओम शङ्करहिताय नमः, ओम सृष्टिहेतुकपर्दिने नमः, ओम वृषारूढ़ाय नमः, ओम शूलहस्ताय नमः, ओम स्थितिः संहारकारिण्ये नमः, ओम मंदस्मिताय नमः, ओम स्कंदमाताय नमः, ओम शुद्धचित्ताय नमः, ओम मुनिसुताय नमः, महाभगवत्यै नमः, ओम दक्षाय नमः, दक्षाध्वरविनाशिन्यै नमः, ओम सर्वार्थदात्रै नमः, ओम सावित्र्यै नमः, ओम सदाशिवकुटुम्बिने नमः, ओम नित्यसुन्दर सर्वाज्ञै नमः, सच्चिदानंद लक्षणाय नमः, ओम सर्वदेवता सपूजिताय नमः, शंकरप्रियवल्लभाय नमः, सर्वाधाराय नमः, ओम महासाध्वै नमः। ओम श्री अन्नपूर्णा अष्टोत्तर शतनामावली समाप्तम्।